ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच नरकन्निहतं श्रुत्वा तथोद्वाहं च जोषिताम् कृष्णेनैकेन बह्वीनां तद्दिदृक्षुस्म नारदः। चित्रं बतैतदेकेन वपुषा युगपत्पृथक् गृहेषु द्व्यष्टसाहस्रं स्त्रिय एक उदावहत्। इत्युत्सुको द्वारवतीं देवर्षिर्द्रष्टुमागमत् पुष्पितोपवनारामद्विजालिकुलनादिताम् उत्फुल्लेन्दीवराम्भोजकल्हारकुमुदोत्पलैः छुरितेषु सरस्सूच्चैः कूजितां हंससारसैः प्रासादलक्षैर्नवभिर्जुष्टां स्फाटिकराजतैः महामरकतप्रख्ये स्वर्णरत्नपरिच्छदैः विभक्तरथ्यापथ चत्वरापणैः शालासभाभिरुचिरां सुरालयैः संसिक्तमार्गाङ्गणवीथिदेहलें पतत्पताकाध्वजवारितातपाम् तस्यामन्तःपुरं श्रीमदर्चितं सर्वधिष्ण्यपैः हरे स्वकौशलं यत्र त्वष्ट्राकार्ष्ण्येन दर्शितम् तत्र षोडशभिः सद्मसहस्रैः समलङ्कृतम् विवेशैकतमं शौरेः पत्नीनां भवनं महत् विष्टब्धं विद्रुमस्तम्भैर्वैदूर्यफलकोत्तमैः इन्द्रनीलमयैः कुड्यैर्जगत्या चाह तत्विषा वितानैर्निर्मितैस्त्वष्ट्रा मुक्तादामविलम्बिभिः दान्तैरासनपर्यङ्कैर्मण्युत्तमपरिष्कृतैः दासेभिर्निष्ककण्ठेभिः सुवासोभिरलङ्कृतम् पुंभिः सकञ्चुकोष्णेशसुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिर्निरस्तध्वान्तं विचित्रवलभीषु शिखण्डिनोऽङ्ग नृत्यन्ति यत्र विहिता गुरुधूपमक्षैर्निर्यान्तमीक्ष्य घनबुद्धजवुन्नदन्तः तस्मिन् समानगुणरूपवयस्सु वेषदासी सहस्रजुतयानुसवं गृहिण्या विप्रोददर्श चमरव्यजनेन रुक्मदण्डेन सात्वतपतिं परिवीजयन्त्या तं सन्निरीक्ष्य भगवान् सहसोत्थितः श्रीपर्यङ्कतः सकलधर्मभृतां वरिष्ठः आनम्यपादयुगलं शिरसा किरीटजुष्टेन साञ्जलिरवीविशदासने स्वे तस्यावनिज्यचरणौ तदपस्वमूर्ध्ना बिभ्रज्य गद्गुरुतरोऽपि सतां पतिर्हि ब्रह्मण्यदेव इति यद्गुणनामयुक्तं तस्यैव यच्चरणशौचमशेषतीर्थम् सम्पूज्य देवर्षिवर्यमृषिः पुराणो नारायणो नरसखो विधिनोदितेन वाण्याभिभाष्यमितयामृतमिष्टजातं प्राह प्रभो भगवते करवामहे किम्। नारद उवाच नैवाद्भुतं त्वयि विभोऽखिललोकनाथे मैत्रीजनेषु सकलेषु दमःखलानां निःश्रेयसाय हि जगत्स्थितिरक्षणाभ्यां स्वैरावतार उरुगाय विदाम सुष्ठु दृष्टं तवाङ्घ्रिजुगलं जनतापवर्गं ब्रह्मादिभिर्हृदि विचिन्त्यमगाधबोधैः संसारकूपपतितोत्तरणावलम्बं ध्यायंश्चराम्यनुगृहाण यथा स्मृतिः स्यात् ततोऽन्यदा विशद्गेऽहं कृष्णपत्न्याः स नारदः योगेश्वरेश्वरस्याङ्गयोगमाया विवित्सया दीव्यन्तमक्षैस्तत्रापि प्रियया चोद्धवेन च पूजितः परया भक्त्या प्रत्युत्थानासनादिभिः पृष्टश्च विदुषे वासौ कदा यातो भवानिति क्रियते किन्नु पूर्णानामपूर्णैरस्मदादिभिः अथापि ब्रूहि नो ब्रह्मन् जन्मैतच्छोभनं कुरु स तु विस्मित उत्थाय तूष्णीमन्यदगाद्गृहम् तत्राप्यचष्ट गोविन्दं लालयन्तं सुताञ्छिशून्
ततोऽन्यस्मिन् गृहे पश्यन्मज्जनाय कृतोद्यमम् जुह्वन्तं च वितानाग्नीन् यजन्तं पञ्चभिर्मखैः भोजयन्तं द्विजान् क्वापि भुञ्जानमवशेषितम् क्वापि सन्ध्यामुपासीनं जपन्तं ब्रह्मवाग्यतम् एकत्र चासि चर्मभ्यां चरन्तमसि वर्त्मसो अश्वैर्गजैरथैः क्वापि विचरन्तं गदाग्रजम् क्वचिच्छयानं पर्यङ्के स्तूयमानं च वन्दिभिः मन्त्रयन्तं च कस्मिंश्चिन्मन्त्रिभिश्चोद्धवादिभिः जलक्रीडारतं क्वापि भारमुख्याबलावृतम् कुत्रचिद्विजमुख्येभ्यो ददतङ्गास्वलङ्कृताः इतिहासपुराणानि शृण्वन्तं मङ्गलानि च हसन्तं हास्यकथया कदाचित् प्रियया गृहे क्वापि धर्मं सेवमानमर्थकामौ च कुत्रचित् ध्यायन्तमेकमासीनं पुरुषं प्रकृतेः परं शुश्रूषन्तं गुरोन् क्वापि कामैर्भोगैः सपर्यया कुर्वन्तं विग्रहं कैश्चित् सन्धिं चान्यत्र केशवम् कुत्रापि सह रामेण चिन्तयन्तं सतां शिवम् पुत्राणां दुहितॄणां च काले विद्युपयापनम् दारैर्वरैस्तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्थापनोपानयनैरपत्यानां महोत्सवान् वीक्ष्य योगेश्वरेशस्य येषां लोकाविसिस्मिरे यजन्तं सकलान् देवान् क्वापि क्रतुभिरोर्जितैः पूर्तयन्तं क्वचिद्धर्मं कूपाराममठादिभिः चरन्तं मृगयां क्वापि हयमारुह्य सैन्धवम् घ्नन्तं ततः पशोन्मेध्यान् परीतं यदुपुङ्गवैः अव्यक्तलिङ्गं प्रकृतिष्वन्तः पुरगृहादिषु क्वचिच्चरन्तं योगेशं तत्तद्भावबुभुत्सया अथोवाच हृषीकेशं नारदः प्रहसन्निव योगमायोदयं वीक्ष्य मानुषीमीयुषो गतिम् विदाम योगमायास्ते दुर्दर्शा अपि मायिनाम् योगेश्वरात्मन्निर्भाता भवत्पादनिषेवया अनुजानीहि मान् देवलोकांस्ते यशसा प्लुतान् पर्यटामि तवोद्गायन् लीलां भुवनपावनीम् श्रीभगवानुवाच ब्रह्मन् धर्मस्य वक्ताहं कर्ता तदनुमोदिता तच्छिक्षयन् लोकमिममास्थितः पुत्रमाखिदः श्रीशुक उवाच इत्याचरन्तं सद्धर्मान् पावनान् गृहमेधिनां तमेव सर्वगेहेषु सन्तमेकं ददर्शः कृष्णस्यानन्तवीर्यस्य योगमाया महोदयम् मुहुर्दृष्ट्वा ऋषिरभूद्विस्मितो जातकौतुकः इत्यर्थकामधर्मेषु कृष्णेन श्रद्धितात्मना सम्यक् सभाजितः प्रीतस्तमेवानुस्मरन् ययौ एवं मनुष्यपदवीमनुवर्तमानो नारायणोऽखिलभवाय गृहीतशक्तिः रेमेऽङ्गषोडशसहस्रवराङ्गनानां सव्रीडसौहृदनिरीक्षणः सजुष्टः यानीह विश्वविलयोद्भववृत्तिहेतुः कर्माण्यनन्यविषयाणि हरिश्चकार यस्त्वङ्गगायति शृणोत्यनुमोदते वा भक्तिर्भवेद्भगवति ह्यपवर्गमार्गे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णगार्हस्थ्यदर्शनं नामैकोनसप्ततितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।